अथ द्वितीयोऽध्यायः। हरिः ॐ सोमपुनानो अर्षति सहस्रधारो अत्यविः वायोरिन्द्रस्य निष्कृतम् पवमानमवस्य वो विप्रमभिप्रगायता सुष्वाणं देववीतये पवन्ते वाजसातये सोमाः सहस्रपाजसः गृह्णाना देववीतये ऊतनो वाजसातये पवस्व बृहतीरिषाः द्युमदिन्दो सुवीर्यं तेन सहस्रिणं रयिं पवन्तामा सुवीर्यं सुवाना देवास इन्दवः अत्याहियानान हेत्रभेरस्रग्रं वाजसातये वीवारमव्यमाशवाः वाश्रा अर्षन्तीन्दवोऽभिवत्सन्नधेनवाः दधन्वीरे गभस्योः जुष्ट इन्द्राय मत्सरपवमानकनिक्रदत विश्वा अपद्विषो जहि अफघ्नन्तो अरावणपवमाना स्वर्दृशाः योना व्रतस्य सीदता परिप्रासिषदत्कविः सिन्धोरूर्मावधिश्रितः कारं बिभ्रत्पुरुस्प्रहम् गिरायदी सबन्धवः पञ्चव्राता अपश्यवाः परिष्कृण्वन्ति धर्णसिं आदस्य शुष्मिणो रसे विश्वे देवा अमत्सता यदि गोभिर्वसायते नीरीणानो विधावति जहच्छर्याणि तान्वा अत्रा सञ्जिघ्नते युजा नप्तीभिर्यो विवस्वतः शुभ्रो नमामृजे युवा गाक्रण्वानो न निर्णिजम् अतिश्रितीतिरश्चता गव्याजिगात्यण्व्या वग्नुमीयर्तियं विदे अभिक्षिपः समग्मत मर्जयन्ति ऋषस्पतिं पृष्टाग्रभ्णत वाजिनाः परिदिव्यानि मर्मृषद्विश्वानि सोमपार्थिवा वसूनि याह्यस्मयुः येष धियायात्यण्व्या शूरोरथेभिराशुभिः गच्छन्निन्द्रस्य निष्कृतम् एष पुरुधियायते बृहते देवतातये यत्रामृतास आसते एष हितो विनीयतेऽन्तः शुभ्रावतापथा
यदी तुञ्जन्ति भूर्णयः येष शृङ्गाणि दुदुवच्चिषीते यूथ्योवृषा नृम्णा दधान ओजसा एष रुक्मिभिरीयते वाजी शुभ्रेभिरंशुभिः पतिस्सिन्धूनां भवन् एष वसूनि पिबदना परुषाय इवां अति अवशादेषु गच्छति एतं रजन्ति मर्ज्यमुपद्रोणेष्वायवाः प्रचक्राणं महीर्षाः एतमुत्यं दशक्षिपो मृजन्ति सप्तधीतयाः स्वायुधं मरिन्तमं प्रते सोतार ओण्यो रसम्मदाय घृष्वये सर्गो न तत्येतशः कृत्वा दक्षस्य रथ्यमपोवसानमन्दसा गोषामण्वेषु सश्चिमा अनप्तमप्स्तु दुष्टरं सोमं पवित्र आसृजा पुनीहीन्द्राय पातवे प्रपूनानस्य चेतसा सोमपवित्रे अर्षति कृत्वा सदस्थमासदत प्रत्वा नमोभिरिन्दव इन्द्रसोमा असृक्षता महेभराय कारिणाः पूनानो रूपे अव्यये विश्वार्षन्नभिश्रियाः शूरो न गोषु तिष्ठति दिवो न सानु पिप्युषी धारा सुतस्य वेधसाः वृथा पवित्रे अर्षति त्वं सोम विपश्चितन्तना पुनान आयुषु अव्यो वारं विधावसि प्रनिम्नेनेव सिन्धवो घ्नन्तो वृत्राणि भूर्णयः सोमा असृग्रमाशवाः अभिसुवाना स इन्दवो व्रष्टय पृथिवीमिव इन्द्रं सोमासो अक्षरन् अत्यूर्मिर्मत्सरो मदः सोम पवित्रे अर्षति विघ्नं द्रक्षांसि देवयुः आकलशेषु धावति पवित्रे परिषिच्यते उक्थैर्यज्ञेषु वर्धते अतित्रि सोमरोचनारोहन्नभ्राजसे दिवम् इष्णन् सूर्यन्न चोदयः अभिविप्रा अनुषत मूर्धं यज्ञस्य कारवाः दधानाश्चक्षसि प्रियं तमुत्वा वाजिनं नरो धीभिर्विप्रा अवस्यवाः व्रजन्ति देवतातये मधोर्धारा मनुषरतीव्रसदस्थमासदः चारुर्रताय पीतये
परिसुवानो गिरिष्ठा पवित्रे सोमो अक्षाः मदेषु सर्वधा असि त्वं विप्रस्त्वं कविर्मधुप्रजातमन्धसः मदेषु सर्वधा असि तव विश्वे सजोषसो देवास प्रीतिमाशता मदेषु सर्वधा असि आयु विश्वा निवार्या वसूनिहस्तयोर्दधे मदेषु सर्वधा असि य इमे रोदसी बहि सम्मातरेव दोहते मदेषु सर्वधा असि परियो रोदसी उभे सद्यो वाजेभिरर्षति मदेषु सर्वधा असि सशुष्मी कलशेष्वा पूनानो अचिक्रदत मदेषु सर्वधा असि यत्सोमचित्रबुक्थ्यं दिव्यं पार्थिवं वसु तन्न पुनान आभर युवं हिस्तस्वर्पति इन्द्रश्च सोमगोपति ईशानापिप्यतन्धियाः वृषा पुनान आयुषुस्तनयन्नधिबर्हिषि हरिःसंयोनिमासरत अवावशन्तधीतयो प्रषभस्याधिरेतसि सूनोर्वत्सस्य मातराः कुविद्वृषण्यन्तीभ्यः पूनानो गर्भमादधत या शुक्रं दुहते पयाः उपशिक्षापतस्थुषो भियसमाधेहि शत्रुषु पवमानविदारयिं निशत्रोः सोमवृष्ण्यं निशुष्मं निवयस्तिरा दूरे वा सतो अन्तिवा प्रकविर्देववीतये व्यो वारेभिरर्षति साह्वान् विश्वा अभिस्पृधाः सहिष्मा जरित्रभ्य आवाजं गोमन्तमिन्वति पवमानः सहस्रिणम् परिविश्वा नीचेतसा मृषसे पवसे मती स नः सोमश्रवो विदः अभ्यर्ष बृहद्यशो मघवद्भ्यो ध्रुवं रयिं इषं स्तोत्रभ्य आभरा त्वं राजेवसुव्रतो गिरः सोमाविवेशिथा पूनानो वह्ने अद्भुता सवह्निरप्सु दुष्टरो मृज्यमानो गभस्त्योः सोमश्च मूषुसीदति क्रीडुरुमहो नमं भयुपवित्रं सोमगच्छसि दधत् स्तोत्रे सुवीर्यम् एते धावन्तीन्दवः सोमा इन्द्राय घृष्वयः मत्सरासस्वर्विदाः प्रवृण्वन्तो अभिजसृष्वये वरिवो विदाः स्वयं स्तोत्रेव यस्कृताः
व्रथा क्रीळन्त इन्दव सदस्थबभ्ये कमित सिन्धोरूरुमाव्यक्षरन् एते विश्वा निवार्यापवमानास आशता हीतान सप्तयोरथे आस्मिन् पीशंगमिन्दवो दधाता वेनमादिशे यो अस्मभ्यमरावा रबुर्नरथ्यं नवं दधाता केतमादिशे शुक्रापवध्वमरणसा येत उत्ये अविवशन् काष्टा वाजिनो अक्रता सतप्रासा विशुर्मतिं येते सोमास आशवो रथा इव प्रवाजिनाः सर्गा सृष्टा अहिषता येते वाता इवोरव पर्जन्यस्येव वृष्टयाः अग्नेरिव भ्रमावृथा एते पूता विपश्चितः सोमा सोदध्याशिरः विपाव्यान शुर्ध्याः येते मृष्टा अमर्त्या सस्रवां सोनशश्रमुः यक्षन्त पथोरजाः येते पृष्टा निरोदसोर्विप्रयन्तो व्यानशुः उतेदमुत्तमं रजाः तन्तुं तन्वानमुत्तममनुप्रवत आशता उतेदमुत्तमायम् त्वं सोमपणिभ्य आवसुगव्यानिधारयः ततं तन्तुमचिक्रदः सोमा अस्रग्रमाशवो मधोर्मदस्य धारया अभिविश्वानि काव्या अनुप्रत्नास आयव पदन्नवीयो अक्रमुः रुचेजनन्त सूर्यम् आपवमाननोभरार्यो अदाशुषोगयम् क्रधि प्रजावतीरिषाः अभिसोमास आयवप्पवन्ते मद्यं मदम् अभिकोशं मधुश्चुतं सोमो अर्षति धर्णसिर्दधान इन्द्रियं रसं सुवीरो अभिशस्तिपाः इन्द्राय सोमपवसे देवेभ्यः सधमाद्याः इन्दो वाजं शिशाससी अस्य पीत्वा मदानामिन्द्रो वृत्राण्यप्रति जघान जघन चनु प्रसोमासु अधन्विषुप्पवमानास इन्दवः श्रीणाना अप्सुमृञ्जता अभिगावो अधन्विषोरापो न प्रवतायतीः पूनाना इन्द्रमाशता प्रपवमानधन्वसी सोमेन्द्राय पातवे द्रभिर्यतो विनीयसे त्वं सोमद्रमादनपवस्व चर्षणी सहे सस्निर्यो अनुमाद्याः इन्दो यदद्रिभिः सुतः
पवित्रं परिधावसि अरमिन्द्रस्य धाम्ने पवस्वव्रत्रहन्तमोक्थेभिरनुमाद्याः शुचिपावको अद्भुतः शुचिपावक उच्यते सोमसुतस्य मध्वाः देवावीरघशंसः पवस्वदक्षसाधनो देवेभ्य पीतये हरे मर्द्भ्यो वायवे मदाः पवमान धियाहीतो भियोनिं कनीकृदत धर्मणा वायुमाविशा सन्देवैशोभते वृषा कविर्यो नावधिप्रियः वृत्रहा देववीतमः विश्वारूपाण्या विशन् पूनानो याति हर्यतः यत्रामृता स आसते अरुषो जनयन् गिरः सोमपवत आयुषक इन्द्रं गच्छन् कविक्रतुः आपवस्वमरिन्तमपवित्रं धारया कवे अर्कस्य योनिमासदम् तममृक्षन्तवाजिनमुपस्थे अदितेरधि विप्रासो अण्व्याधिया तङ्गावो अभ्यनूषत सहस्रधारमक्षीतम् इन्दुं धर्तारमा दिवः तं वेधा मेधया ह्यन्पवमानमधिद्यवी धर्णसिंभूरिधायसं तमह्यन्भुर्जोर्धिया संवसानं विवस्वतः पतिं वाचो अदाभ्यं तं सानावधि जामयो हरिं हिन्वन्त्यद्रिभिः हर्यतं भूरि चक्षसं तन्त्वा हिन्वन्ति वेधसप्पवमानगिरावृधम् इन्दविन्द्राय मत्सरम् एष कविरभिष्टुत पवित्रे अधितोषते पूनानो घृन्नपसृधाः एष इन्द्राय वायवे स्वर्जित् परिषिच्यते पवित्रे दक्षसाधनः एष रभिर्विनीयते दिवो मूर्धा वृषा सुतः सोमो वनेषु विश्ववित एष गव्यूरचिक्रदत्पवमानो हिरण्ययुः इन्दुस्सत्राजिदस्त्रतः एष सूर्येण हासते पवमानो अधिद्यवी पवित्रे मत्सरो मदाः एष शुष्म्यशिष्यदन्तरिक्षे प्रशाहरिः पूनान इन्दुरिन्द्रमा एष वाजीहितोन्द्रभिर्विश्वविन्मनसस्पतिः अव्यो वारं विधावति एष पवित्रे अक्षरत् सोमो देवेभ्यः सुतः विश्वाधामान्याविशन् एष देवशुभायते धियो नावमर्त्यः
वृत्रहा देववीतमः येष वृषा कन्नीकृतदशभिर्जामिभिर्यतः अभिद्रोणानि धावति येष सूर्यमरोचयत्पवमानो विचर्षणिः विश्वाधामानि विश्ववित येष शुष्म्यदाभ्यः सोम पुनानो अर्षति देवावीरघशंसः प्रास्यधारा अक्षरन् वृष्णसुतस्य ऊजसा देवाम् अनुप्रभूषतः सप्तिं वृजन्ति वेधसो गृणन्तकारवो गिरा ज्योतिर्जज्ञानमुख्यम् सुषहा सोमतानि ते पुनानाय प्रभूवसो वर्धा समुद्रमुख्यम् विश्वावसूनि संजयन् पवस्व सोमधारया इनुद्वेषांसि सध्यक रक्षासुनो अररुषस्वनाथ समस्य कस्यचित् नीदो यत्र मुमुच्महे येन्दो पार्थिवं रयिं दिव्यं पवस्वधारया द्युमन्तं शुष्ममाभरा प्रधारा अस्य शुष्मिणो व्रता पवित्रे अक्षरं पूनानो वाच मिष्यति इन्दुर्हियानस्तोत्रभिर्मृज्यमानकनीकृदत इयर्तिवग्नुमिन्द्रियम् आनशुष्मं दृषाह्यं वीरवन्तं पुरुस्प्रहं पवस्व सोमधारया प्रसोमो अतिधारया पवमानो असिष्यदत अभिद्रोणान्यासदम् अप्सुत्वा मधुमत्तमं हरिं हिन्वन्त्यद्रिभिः इन्दविन्द्राय पीतये सुनोता मधुमत्तमं सोममिन्द्राय वज्रिणे चारुं शरधाय मत्सरम् प्रसोमास स्वाध्या अपवमानासो वक्रमुः रयिं कृण्वन्ति चेतनम् दिवस्पृथिव्या अधिभवेन्दो द्युम्नवर्धनः भवावाजानां पतिः तुभ्यं वाता अभिप्रियस्तुभ्यमर्षन्ति सिन्धवः सोमवर्धन्ति ते महाः आप्याय स्वसमेतु ते विश्वतः सोमवृष्ण्यं भवावाजस्य सङ्गते तुभ्यङ्गावो घृतं पयो बभ्रो दुदुह्रे अक्षीतं वर्षिष्ठे अधिसानवी स्वायुधस्य ते सतो भुवनस्य पते वयम् इन्दो सखित्वमुष्मसि प्रसोमासो मदच्युतश्रवसेनो मघोनाः सुता विदधे अक्रमुः आदीं त्रितस्य योषणो हरिं हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये आदीं हंसो यथा गणं विश्वस्याविवशन्मतिम्
अत्यो न गोभिरज्यते उभे सोमा वचा कर्षन् मृगो न तक्तो अर्षसि सीदं धृतस्य योनिमा अभिगावो अनुषत योषाचारमिव प्रियम् अगन्नाजिं यथा हितम् अस्मेधे द्युमद्यशो मघवद्भ्यश्च मह्यञ्च सनिं मेधामुतश्रवाः प्रसोमासो विपश्चितो पानयन्त्यूर्मयाः वनानि महिषा इव अभिद्रोणानि बभ्रवः शुक्रा ऋतस्य धारया वाजं गोमन्तमक्षरन् सुता इन्द्राय वायवे वरुणाय मरुद्भ्याः सोमा अर्षन्ति विष्णवे तिस्रो वाच उदीरते गावो मिमन्ति धेनवाः हरिरेति कनीकृदत अभिब्रह्मीरनुषत यौहीरतस्य मातराः मर्मृज्यन्ते दिवशिशुं रायस्स मुद्रांश्चतुरोऽस्मभ्यं सोमविश्वताः आपवस्वसहस्रिणाः प्रसुवानो धारयातने दुर्हिन्वानो अर्षति रुजद्रुह्हाव्योजसा सुत इन्द्राय वायवे वरुणाय मरुद्भ्याः सोमो अर्षति विष्णवे व्रषाणं व्रषभिर्यतं सुन्वन्ति सोममद्रिभिः दुहन्ति शक्मनापयाः भुवत्रितस्य मर्जो भुवदिन्द्राय मत्सरः संरूपैरज्यते हरिः अभिमृतस्य विष्टपं दुहते प्रश्नीमातरः चारुप्रियतमं हविः समेन मर्हुता इमा गिरो अर्षन्ति सश्रुताः धेनुर्वाश्रो अविवशत आनपवस्वधारया पवमानरयिं प्रथुं यया ज्योतिर्विदासीनः इन्दो समुद्रमिङ्खय पवस्व विश्वमेजया रायो धर्ता न ओजसा त्वया वीरेण वीरवो हिष्याम प्रतन्यतः क्षराणो अभिवार्यम् प्रवाजमिन्दुरिष्यति शिशासनवाजसार्षिः व्रता विदान आयुधा तङ्गीर्भिर्वाचमीङ्खयं पूनानं वासयामसि सोमं जनस्य गोपतिम् विश्वो यस्य व्रते जनो दाधार धर्मणस्पतेः पुनानस्य प्रभुवसो असर्जिरथ्यो यथा पवित्रे चम्बो सुतः कार्ष्मन् वाजिन्यक्रमीत् सवह्निः सोम जाग्रविप्पवस्वदेववीरति अभिकोशं मधुश्च्युतम्
सनो ज्योतींषि पूर्व्यपवमान विरोचया कृत्वे दक्षायनो हिनु शुंभमानरतायुभिर्मृज्यमानो गभस्त्योः पवते वारे अव्यये सविश्वा दाशुषेव सुसोमो दिव्यानि पार्थिवा पवतामान्तरिक्ष्या आदिवस्प्रष्टमश्वयुर्गव्ययुः सोमरोहसि वीरयुश्शवसस्पते ससुत पीतये वृषा सोम पवित्रे अर्षति विघ्नं द्रक्षांसि देवयुः स पवित्रे विचक्षणो हरिरर्षति धर्णसिः अभियोनिं कनीकृदत सवाजीरोचनादिवपवमानो विधावति रक्षोहावारमव्ययम् सत्रितस्याधीसान विपवमानो अरोचयत् जामिभिः सूर्यं सहा सुवृत्रः वृषा सुतो वरिवो विददाभ्यः सोमो वाजविवासरत् स देव कविनेषीतोऽभिद्रोणानि धावति इन्दुरिन्द्राय मंहना एष उस्य वृषारथो यो वारेभिरर्षति गच्छन्वाजं सहस्रिणम् एतं कृतस्य योषणो हरिं हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये एतत्यं हरितो दश मुर्मृज्यन्ते अपस्युवाः याभिर्मदाय शुम्भते एषस्य मानुषीष्वा श्येनो न विक्षुषीदति गच्छन् जारो न योषितम् एषस्य मद्यो रसो वचष्टे दिवशिशुः य इन्दुर्वारमाविशत एषस्य पीतये सूतो हरिरर्षति धर्णसिः क्रन्दन्योनिमभिप्रियम् आशुरर्ष बृहन्मते परिप्रियेण धाम्ना यत्र देवा इति ब्रवन् परिष्कृण्वन्ननीष्कृतं जनाय यातयन्निषाः वृष्टिं दिव परिस्रवा सुतयेति पवित्र आत्विषिन्दधानवोजसा विचक्षाणो विरोचयन् अयं स यो दिवस्परिरघूयामा पवित्र आ सिन्धोरूर्माव्यक्षरत आविवासन् परावतो अथो अर्वावतः सुतः इन्द्राय सिच्यते मधु समीचीना अनुषत हरिं हिन्वन्त्यद्रिभिः योनाव्रतस्य सीदता पूनानो अक्रमीदभिविश्वाम्रधो विचर्षणिः शुम्भन्ति विप्रं धीतिभिः आयोनिमरुणोरुह्वद्गमनिन्द्रं वृषासुतः ध्रुवे सदसि सीदति
नूनो रयिं महामिन्दोऽस्मभ्यं सोम विश्वताः आपवस्वसहस्रिणं विश्वासोमपवमानद्युम्नानीन्दवाभरा विदासहस्रिणीर्षाः स नः पुनान आभररयिं स्तोत्रे सुवीर्यं जरितुर्वर्धया गिराः पुनान इन्दवाभर सोमद्विबरहसं रयिं व्रषन्निन्दो न उक्थ्यं प्रयेगावो न भूर्णयस्त्वेषा अयासो अक्रमुः घ्रन्तकृष्णामपत्वचं सुवीतस्य मनामहेति सेतुं दुराव्यं साह्वांसोदस्युमं व्रतम् शृण्वे वृष्टेरिव स्वनपवमानस्य शुष्मिणाः चरन्ति विद्युतो दिवि आपवस्वमहिमिषं गोमदिन्दो हिरण्यवत् अश्वावद्वाजवत् सुतः सपवस्व विचर्षण आमहीरोदसी प्रणा उषा सूर्यो न रश्मिभिः परिणः शर्मयन्त्याधारया सोम विश्वताः सरारसेव विष्टपम् जनयन् रोचना दिवो जनयन् नप्सु सूर्यं वसानोगा अपोहरीः येष प्रत्नेन मन्मना देवो देवेभ्यस्परि धारयापवते सुतः वाव्रधानाय तूर्वये पवन्ते वाजसातये सोमासहस्रपाजसः दुहान प्रद्युमित्पय पवित्रे परिशिच्यते क्रन्दन् देवाम् अजीजनत् अभिविश्वा निवार्याभिदेवावृताव्रधाः सोमः पुनानो अर्षति गोमन्नः सोमवीरवदश्वावद्वाजवत्सुतः पवस्व बृहतीर्षाः यो अत्य इव मृज्यते गोभिर्मदाय हर्यतः तङ्गीर्भिर्वासयामसी तन्नो विश्वा अवस्युवो गिरः शुम्भन्ति पूर्वथा इन्दुमिन्द्राय पीतये पूनानो याति हर्यतः सोमो गीर्भिः परिष्कृतः विप्रस्य मेध्यातिथेः पवमानविदारयिमस्मभ्यं सोम सुश्रियम् इन्दो सहस्रवर्चसम् इन्दुरत्यो न वाजस्रत्कनीक्रन्ति पवित्र आ यदक्षारति देवयुः पवस्ववाजसातये विप्रस्य गृणतो व्रधे सोमरास्व सुवीर्यम् ऋचो अक्षरे परमे व्यो मन्यस्मिन् देवा अधि विश्वे निषेदुः यस्तन्न वेद किं व्रजा करिष्यति य इत्तद्विदुस्त इमे समासते ॐ इति पवमाने द्वितीयोऽध्यायः।
ॐ श्री गणेशाय नमः। सर्वेभ्यो देवेभ्यो नमः। गुरुभ्यो नमः। माता पितृभ्यो नमः। गणनाथ सरस्वती रविशुक्र बृहस्पति पञ्चैतानि स्मरे नित्यं वेदवाणी प्रवर्तते। अथ पवमानसूक्तम् अथ प्रथमोऽध्यायः। हरिः ॐ स्वादिष्ठया मदिष्ठया पवस्वसो मधारया इन्द्राय पातवे सुतः रक्षोहा विश्वचर्षणीरभियोनि मयोहतम् द्रुणासदस्थमासदत वरीवोधातमो भव मंहिष्ठो व्रत्रहन्त महा पर्षीराधो मघोनाम् अभ्यर्षमहानां देवानां वीतिमन्धसा अभिवाजमुतश्रवाः त्वामच्छाचरामसि तदिदर्थं दिवे दिवे इन्दोत्वेन आशसाः पूनातीते परिश्रुतं सोमं सूर्यस्य दुहिता वारेण शश्वतातना तमीमण्वी समर्य आग्रभ्रन्ति योषणो दश स्वसारपार्ये दिवि तमीं हिन्वन्त्यग्रुवो धमन्ति बाकुरं धृतिं त्रिधातुवारणं मधु अभि ममघ्न्या उत श्रीणन्ति धेनवशिशुं सोममिन्द्राय पातवे अस्येदिन्द्रो मदेष्वा विश्वा वृत्राणि जिघ्नते शूरो मघा च मंहते पवस्वदेववीरति पवित्रं सोमरम्ह्या इन्द्रमिन्दो प्रशाविषा आवचस्व महिप्सरो वृषेन्दो द्युम्नवत्तमः आयोनिं धर्णसि सदः अधुक्षतप्रियं मधु धारासुतस्य वेधसाः अपोवसिष्टसुक्रतुः महान्तं त्वा महीरन्वापो अर्षन्ति सिन्धवः यद्गोभिर्वासयिष्यसे समुद्रो अप्सुमामृजे विष्ठम्बो धरुणो दिवः सोमपवित्रे अस्मयुः अचीक्रदद्वृषा हरिर्महान् मित्रो न दर्शतः संसूर्येण रोचते
गिरस्त इन्दवोजसा मर्मृज्यन्ते अपस्युवाः याभिर्मदाय शुम्भसे तन्त्वामदाय घृष्वय उलोककृत्नुमीमहे तव प्रशस्तयो महीः अस्मभ्यमिन्दविन्द्रयुर्मध्वपवस्वधारया पर्जन्यो वृष्टिमा इव गोषा इन्दो नृषा अशिश्वसा वाजसा उता आत्मा यज्ञस्य पूर्व्यः एष देवो अमर्त्य पर्णवीरिवदीयति अभिद्रोणान्यासदम् एष देवो विपाकृतो त्युहरांसि धावति पवमानो अदाभ्यः एष देवो विपन्युभिः पवमानर्तायुभिः हरिर्वाजाय मृज्यते एष विश्वानिवार्याशूरो यन्निवसत्वभिः पवमानस्य शासति एष देवो रथर्यति पवमानो दशस्यति आविष्कृणोति वग्वनुम् एष विप्रैरभिष्टुतोऽपो देवो विगाहते दधद्रत्नानि दाशुषे एष दिवं विधावति तिरोरजां सीधारया पवमानकनीकृदत एष दिवं व्यासरत्तिरोरजांस्यस्पृतः पवमानस्वध्वरः एष प्रत्नेन जन्मना देवो देवेभ्यः सुतः हरिपवित्रे अर्षति एष उस्य पूर्वव्रतो च ज्ञानो जनयन्निषाः धारया पवते सुतः सना च सोमजेषि च पवमानमहिश्रवाः अथानु वस्य सस्कृधि सना ज्योतिः सना स्वार्विश्वा च सोमसौभगा अथानु वस्य सस्कृधि सना दक्षमुतक्रतुमप सोममृधो जहि अथानु वस्य सस्कृधि पवीतारपुनीतन सोममिन्द्राय पातवे अथानु वस्य सस्कृधि त्वं सूर्येन आभज तव कृत्वा तवोतिभिः अथानु वस्य सस्कृधि तव कृत्वा तवोतिभिर्जोपश्येम सूर्यम् अथानु वस्य सस्कृधि अभ्यर्षस्वायुध सोमद्विवरः संव्रयिम् अथानु वस्य सस्कृधि अभ्यार्षान पच्युतो रयिं समत्सु सा सहिः
अथानो वस्य सस्कृधि त्वाम यज्ञैरवीव्रधन् पवमानविधर्मणि अथानो वस्य सस्कृधि रैन्नश्चित्रमश्विनमिन्दो विश्वायुमाभरा अथानो वस्य सस्कृधि समिद्धो विश्वतस्पति पवमानो विराजति प्रीणन् वृषा कनीकृदत तनून पात् पवमानश्रृंगे शिशानो अर्षति अन्तरिक्षेण रारजत ईळेण्यपवमानो रैर्विराजति द्युमान् मधोर्धाराभिरोजसा बर्हि प्राचीनमोजसा पवमानस्तृणन् हरिः देवेषु देवईयते उदातैर्जिहते बृहद्वारो देवीर्हिरण्यैः पवमानेन सुष्टुताः सुशिल्पे बृहति मही पवमानो वृषण्यति नक्तो शासा न दर्शते उभा देवान्द्रुचक्षसा होतारा दैव्याहुवे पवमान इन्द्रो वृषा भारती पवमानस्य सरस्वतीला मही इमन्नो यज्ञमागमन् तिस्रो देवी सुपेशसः त्वष्टारमग्रजां गोपां पुरो यावानमाहुवे इन्दुरिन्द्रो वृषा हरिपवमानप्रजापतिः वनस्पतिं पवमान मध्वासमं धिधारया सहस्रवर्षं हरितं भ्राजमानं हिरण्ययम् विश्वे देवा स्वाहा कृतिं पवमानस्यागता वायुर्बृहस्पतिः सूर्योऽग्निरिन्द्रः सजोषसः मन्द्रया सोमधारया वृषा पवस्वदेवयुः अव्यो वारेष्वस्मयुः अभित्यं मद्यं मदमिन्दवीन्द्र इति क्षरा अभिवाजिनो अर्वतः अभित्यं पूर्व्यं मदं सुवानो अर्षपवित्र आ अभिवाजमुतश्रवाः अनुद्रप्सा स इन्दव आपो न प्रवतासरन् पूनाना इन्द्रमाशता यमत्यमिव वाजिनं रुजन्ति योषणो दश वने क्रीडन्तमत्यविं तङ्गोभिर्वृषणं रसम्मदाय देववीतये सुतम्भराय संसृजा देवो देवाय धारयेन्द्राय पवते सुतः पयो यदस्य पीपयत
आत्मा यज्ञस्य रम्या सुष्वाण पवते सुतः प्रत्नं निपाति काव्यम् एवा पूनान इन्द्रयुर्मदं मदिष्ठवीतये गुहाचिद्दधिषे गिराः अस्रुद्रमिन्दव पथा धर्मं धृतस्य सुश्रियाः वीदानास्य योजनम् प्रधारा मध्वो वग्रियो महीरपो विगाहते हविर्हविष्ठुवन्द्याः प्रयुजो वाचो अग्रियो वृषावचक्रदध्वने सद्माभिसत्यो अध्वरः परियत्काव्या कविर्द्रम्णावसानो अर्षति स्वर्वाजीशीषा सती पवमानो अभिस्पृधो विशो राजेव सीदति यदि मृण्वन्ति वेधसाः अव्यो वारे परिप्रियो हरिर्वनेषु सीदति रे भुवनुष्यते मति स वायुमिन्द्रमश्विना साकं मदेन गच्छति रणायो अस्य धर्मभिः आ मित्रा वरुणा भगं मध्वपवन्त ऊर्मयाः वीताना अस्य शक्मभिः अस्मभ्यं रोदसी रयिं मध्वो वाजस्य सातये श्रवो वसूनि संजीतम् एते सोमा अभिप्रियमिन्द्रस्य काममक्षरं वर्धन्तो अस्य वीर्यं पूनानासश्च मूषदो गच्छन्तो वायुमश्विना तेनोधान्तु सुवीर्यम् इन्द्रस्य सोमराधसे पूनानो हार्दिचोदया रतस्य योनिमासदम् मृजन्ति त्वा दशक्षिपो हिन्वन्ति सप्तधीतयाः अनुविप्रा अमादिषुः देवेभ्यस्त्वामदायकं सृजानमतिमेष्याः सङ्गोभिर्वासयामसि पूनानकलशेष्वा वस्त्राण्यरुषो हरिः परिगव्यान्यव्यता मघो न आपवस्वनो जहि विश्वा अपद्विषाः इन्दो सखायमाविशा वृष्टिं दिव परिस्रवद्युम्नं पृथिव्या अधि सहो नत्सोम प्रत्सुधाः दृचक्षसन्त्वा वयम् इन्द्रपीतं स्वर्विदं भक्षीमहि प्रजामिषं परिप्रिया दिव कविर्वयांसि नप्त्योर्हितः सुवानो याति कविक्रतुः प्रप्रक्षयाय पन्यसे जनाय जुष्टो अद्रुहे
वीत्यर्षजनिष्ठया ससूनुर्मातरा शुचिर्जातो जाति अरोचयत महान् महीरतावृधा ससप्तधीतिभिर्हितो नद्यो अजिन्वदद्रुहाः या एकमक्षीवा वृधुः ता अभिसन्तमस्त्रतं महेयुवानमादधुः इन्दोमिन्द्र तव व्रते अभिवहन्नीरमर्त्यः सत्त पश्यति वावहिः क्रीविर्देवीरतर्पयत् अवाकल्पेषु न पुमस्तमांसि सोमयोध्या तानि पुनान जङ्घनः नूनव्यसेन वीयसे सूक्ताय साधया पथः प्रत्नवद्रोचयारुचाः पवमानमहिश्रवो गामश्वं रासिवीरवत सनामेधां सना स्वाहा प्रस्वानासो रथा इवार्वन्तो न श्रवस्यवाः सोमासो राये अक्रमुः हिन्वानासो रथा इव दधन् वीरे गभस्त्योः भरासकारिणामिव राजानो न प्रशस्तिभिः सोमासो गोभिरञ्जते यद्यो न सप्तधातृभिः परिसुवाना स इन्दवो मदाय बर्हणा गिरा सुता अर्षन्ति धारया आपानासो विवस्वतो जनन्त उषसो भगम् सूरा अण्वं वितन्वते अपद्वारामतीनां प्रत्नारण्वन्ति कारवाः वृष्णो हरस आयवाः समीचीना स आसते होतारः सप्तजामयः पदमेकस्य पिप्रतः नाभानाभिन्न आददे चक्षुषित्सूर्ये स च कबीरपत्यमादुहे अभिप्रिया दिवस्पदमध्वर्युभिर्गुहाहितम् सूरः पश्यति चक्षसा उपास्मै गायता नरपवमानायेन्दवे अभिदेवाम् इयक्षते अभिते मधुना पयोथर्वाणो अशिश्रयुः देवं देवाय देवयु सनपवस्व शं गवे शं जनाय शमर्वते शं राजन्नोषधीभ्यः बभ्रवेणुस्वतवसे ऋणाय दिवि स्पृशे सोमाय गाथमर्चता हस्तच्युतेभिरद्रिभिः सुतं सोमं पुनीतना मधावाधावता मधु नमसेदुपसीदत दध्येदभिश्रीणीतना
इंदुमिंद्रे दधातना अमित्रहा विचर्षणि पवस्व सोमशंगवे देवेभ्यो अनुकामकृत इंद्राय सोमपातवे मदाय परिषिच्यसे मनश्चिन्मनस्सस्पतिः पवमान सुवीर्यं रयिं सोमरिरीहिनः इंदविन्द्रेण नो युजा सोमा अस्रग्रमिन्दवसुता ऋतस्य सादने इंद्राय मधुमत्तमाः अभिविप्रा अनुषत गावो वत्सन्नमातराः इन्द्रं सोमस्य पीतये मदच्युत्क्षेति सादने सिन्धोरूर्मावीपश्चित सोमो गौरी अधिश्रितः दिवो नाभाविचक्षणो व्यो वारे महीयते सोमो यः सुकृतुकविः यः सोमकलशेष्वा अन्तःपवित्र आहितः तमिन्दुपरिषस्वजे प्रवाच मिन्दुरिष्यति समुद्रस्याधिविष्टपि जिन्वन्कोशं मधुश्च्युतं नित्यस्तोत्रो वनस्पतिर्धीनामन्तः स वर्दुघाः हिन्वानो मानुषायुगा अभिप्रिया दिवस्पदा सोमो हिन्वानो अर्षति विप्रस्य धारया कविः आपवमानधारय रयिं सहस्रवर्चसम् अस्मेन्दो स्वाभुवम् रचो अक्षरे परमे व्यो वन्यस्मिन् देवा अधि विश्वे निषेदुः यस्तन्न वेद किं रचा करिष्यति य इत्तद् विदुस्त इमे समासते इति पवमाने प्रथमोऽध्यायः ॐ